नमः सर्वेभ्यः नमांसि भूयांसि। संस्कृति मंत्रालयस्य साहित्य अकादमी पक्षतः समर्प्यमाणः आंतर्जालिक साहित्य व्याख्यानमाला अंतर्गते कार्यक्रमे भवद्भ्यः सर्वेभ्यः दर्शकेभ्यः स्वागतम्। हे मित्र बांधवाः, संस्कृते श्लोकरत्नमेकम् एवं कथयति। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नानृतं ब्रूयादेश धर्मः सनातनः। सर्वे जानीमः यत् सर्वे सत्ये प्रतिष्ठितम् इति। अस्माकं पूर्वजैः मुनिभिः एतत् सत्यान्वेषणाय नैकप्रयत्नं कृतम्। वेदोपनिषत् पुराणेषु प्रस्ताविताः विविध जीवनरीतः एव प्रजानां मध्ये समैक्य जीवनाय दोहदं कुर्वन्ति। तदन्तरकाले विलसितं रामायण महाभारते इतिहासद्वयं सामाजिक नैतिक विधाने जीवनरीत्याञ्च विविध पात्रैः नैक विषयान् विशदीकृत्य भारत जीवनवृद्धेः प्रमुख कारणं भवति। कालिदासादि महाकविभिः विविध काव्यरत्नैः अभिव्यक्तं विविध संस्कृति संप्रदाय तत्त्वञ्च केवलं भारतीय जीवन व्यवस्था अपि च विश्वैकमत्याय साधनाय च महदुपकरोति इति कथने न कच्चित् विप्रतिपत्तिः। हे मित्रजनाः, साहित्य अकादम्याः आंतर्जालिक साहित्य व्याख्यानमाला अंतर्गते आयोज्यमाने कार्यक्रमे अद्य संस्कृत परिचर्चा द्रक्ष्यामः। अस्याः परिचर्चायाः विषयः प्राचीन संस्कृत शास्त्रेषु वर्णितम् एकान्तवासस्य वैशिष्ट्यम्। अस्यां परिचर्चायां त्रयः लब्धप्रतिष्ठिताः संस्कृत साहित्यकाराः सन्ति। ते एव ज्ञानवदान्यः श्रीमान् अरुण रंजन महाभागः, सम्मान्यः पंकज कुमार मिश्र महाभागः, मान्यः भरतभूषण ददः महाभागः। प्रप्रथमतः डॉक्टर अरुण रंजन मिश्र महाभागः। डॉक्टर अरुण रंजन मिश्रः 30 ग्रन्थानां रचने संपादने च प्राच्यविद्यायाः सेवाम् अकरोत्। तव जवाधरा मन्मय रेखासु नेत्रप्रान्ते निष्पन्द समयः चेति उत्तराधुनिक काव्यग्रन्थद्वयं विरच्य सा संस्कृत कवितायै नूतनताम् उच्चतां दत्तवान्। प्राच्यविद्याम् अधिकृत्य तस्य शताधिकाः शोधप्रबन्धाः प्रसिद्धाः सन्ति। सम्प्रति महाभागः विश्वभारती केन्द्रीय विश्वविद्यालये संस्कृताचार्य रूपेण अध्यापनं करोति। इदानीं अरुण रंजन महाभागं प्रार्थयामि परिचर्चा विषयस्योपरि भाषणं। अरुण रंजन महाभाग। वंदे संस्कृत मातरम। सर्वेभ्यो नमो नमः। अयि भो, अद्य अहं तु अरुण रंजन मिश्रः शान्तिनिकेतन वास्तव्यः साहित्य अकादमी नवदेहली पक्षतः विनिर्दिष्टं यद् वर्तते शीर्षकभूतं प्राचीन संस्कृत शास्त्रेषु एकान्तवासस्य वैशिष्ट्यमिति तदुपरि किञ्चित् वक्तुकामोऽस्मि। स्मृतिशास्त्रानुसारं नाम भारतीय आश्रम व्यवस्थायां संन्यासाश्रमे, वानप्रस्थाश्रमे, संन्यासाश्रमे च एकान्तवासस्य प्रयोगः बहुत्र दृश्यते, उपदिश्यते च। पुनरपि वर्षा ऋतौ चातुर्मास काले चातुर्मास्य व्रतस्य मूलार्थो भवति एकान्तवासः, येन तपोबल लाभः, आत्मज्ञानं, पुण्यं च लक्ष्यमिति वयं जानीमः। परमेश्वरेण सह निरंतर संयोगार्थं मुनयः एकान्ते साधनां कुर्वन्ति स्म। तदेव भवति एकान्तवासस्य मूलम्। बदरिकाश्रमे नरनारायणयोः अध्यात्म तपस्या पुराण इतिहास प्रसिद्धा। तदुपरि भगवतः बुद्धस्य निरंजना नदी तटे उरुवेला अरण्ये यः संबोधि प्राप्त्यर्थं एकान्तवासः तद् इतिहासैः ऐतिहासिकैस्त स्वीकृतः वर्तते। न केवलं तत्, योगी श्री अरविन्दः 20 वर्षाणि एकस्मिन्नेव कक्षे स्थित्वा स्वतपोबलेन एकान्तवास बलेन च अतिमानस शक्तेः अवतारणं कृतवान्। तथैव
एकान्तवासे किन्तु सर्वदा अध्यात्म लाभः न ईप्सितः। वयं प्राप्नुमः यद् अध्यात्म फलम् अतिरिच्यापि अधिकं किमपि वस्तुगतं प्राप्तुं जनाः यतन्ते स्म। तस्य उदाहरणमपि ददामः रामायणात् आरभ्य। रामायणे नन्दिग्रामे भरतः यद् एकान्तवासे अस्ति तद् भवति राज्यशासनाय, न मुख्यतः अध्यात्मफलाय परन्तु राज्यशासनाय। अतः अत्र एकान्तवासस्य वैशिष्ट्यं किञ्चित् परिवर्तितं भवति। महाभारतेपि तथैव उदाहरणानि सन्ति। राजा प्राचीन राजा कुरु हैहय राजवंशैः भृशं दूषितं कुरुक्षेत्रं स्वतपोबलेन तत्रैव स्थित्वा एकान्तवासे स्थित्वा स्वतपोबलेन धर्मक्षेत्रम् इति कृतवान्। तदुपरि न केवलं तत्, इन्द्रस्य आशीर्वाद तदर्थम् आसीत्। इन्द्रकील पर्वते अर्जुनः पाशुपत अस्त्र प्राप्त्यर्थम् एकान्तवासे आसीत्। पुनश्च एकलव्योऽपि वने धनुर्विद्या साधनाय एकान्ते आसीत्। यथा महाभारते तथैव पुराणेपि वयं प्राप्नुमः यत् शिवपुराणे शिवं प्राप्तुं पार्वती गौरीशिखरे एकाकिनी तिष्ठति। न केवलं तत्, पितृस्नेहं प्राप्तुम् एतद् वर्ण्यते अस्माकं भागवत महापुराणे। पितृस्नेहं प्राप्तुं ध्रुवः वने एकाकी निवसति। ओम नमो भगवते वासुदेवाय इति मन्त्रस्य साधनमपि करोति। तथैव कालिकापुराणे इदम् उच्यते यत् श्रीकालिका स्वस्य देहस्य शुभ्रता प्राप्तये अन्यत्र गत्वा एकान्ते तिष्ठति। शिवेन सह न तिष्ठति, अन्यत्र गत्वा एकान्ते तिष्ठति, साधनं च करोति तस्याः पूर्ववर्णं प्राप्तुं। तद् प्राप्नोति च। तदुपरि वयं पश्यामः यत् निर्वासनरूपकेण एकान्तवासेन अपि पापस्य प्रायश्चित्तोऽपि स्मृतिशास्त्रेषु उपदिष्टः अस्ति। वयमपि तत्र ब्रह्मवैवर्तपुराणे पद्मपुराणे यत् प्राप्नुमः यक्षः निर्वासन प्राप्तः तद्भवति तस्य रामगिरौ एकान्तवासरूपकः एव। किन्तु एतत् यत् सर्वं वदामः तत्र रोगस्य प्रसङ्गः नास्ति। वयम् इदानीं कोरोना पीडिताः, अतः रोगस्य कारणात् कुत्र एकान्तवासः तदुपरि अपि वर्णनीयम् अस्ति किमपि। स्वस्य कुष्ठरोगस्य निराकरणाय शाम्बः, कृष्णस्य पुत्रः शाम्बः तत्र कोणार्के स्थितवान् आसीत्, एकान्ते स्थितवान् आसीत्। अस्माकं जगतः नाथः जगन्नाथः रथयात्रायाः पूर्वं स्वरोगनिवारणाय अनवसर काले एकान्ते तिष्ठति, न कस्य कृते साक्षात् नाम दर्शनं ददाति। अतः सः अपि भवति भगवतः एकान्तवासः। अनेन भावेन वयं रामायणे महाभारते पुराणे विविधेषु शास्त्रेषु प्राप्नुमः एकान्तवासस्य उदाहरणानि। विविध प्राप्त्यर्थं देवाः असुराश्च एकान्ते स्थित्वा ब्रह्मादीन् तपसा तोषयन्ति स्म। तथैव राजगृहेषु साधारणगृहेषु अपि नार्यः एकान्तवासे गत्वा अभिलाषं पूरयन्ति स्म, स्वस्व अभिलाषं पूरयन्ति स्म। न केवलं तत्, वयम् अद्भुतां कथाम् एकं पश्यामः। स्वप्नवासवदत्त नाटके वासवदत्ता यत् समुद्रगृहे तिष्ठति तद्भवति एकान्तवासस्य नाटकीय प्रयोगः। पुनरपि शास्त्र काव्यादीनां रचनार्थमपि मानवाः एकान्ते तिष्ठन्ति स्म। आचार्यः गौडपादः माण्डुककारिका लेखनाय मध्यदेशस्य मान्धाता पर्वत गुहायाम् एकान्ते आसीत्। तथैव नील सरस्वती मन्त्रस्य, चिन्तामणि मन्त्रस्य, रामतारक मन्त्रस्य, हयग्रीवादीनां मन्त्राणां च सिद्धिं कवयः एकान्ते प्राप्तवन्तः। अतएव अस्माकं संस्कृतौ अस्माकं शास्त्रेषु च एकान्तवासस्य महत्त्वं बहुधा वर्तते, बहुवर्तते च। ऋग्वेदे वस्तुतः सर्वेषां शास्त्राणां मूलं भवति वेदः। वेदेषु अपि एकान्तवासस्य सूचनाः उपदेशश्च प्राप्यते। ऋग्वेदे उच्यते पार्थिवे सदने यतस्व, सर्वं न वदामि, अब्जा गोजा ऋतजा अद्रिजा ऋतम्। तथैव यजुर्वेदे उच्यते इदम् अपां संगमे सूर्यस्य विप्रा मतिभिरिहन्ति। सर्वत्रात्र मन्त्रेषु वेदेषु उच्यते यद् वने
नदीकूले नदीसंगमे पर्वतगुहायां च एकान्ते स्थित्वा अध्यात्मं प्राप्तव्यम् इति तत्र उच्यते। स्मृतिशास्त्रे अपि अध्यात्मस्य एकान्तवासस्य महत्त्वं बहु वर्णितम्, उपदेशश्च प्रदत्तः अस्ति। मनुसंहितायां षष्ठाध्याये वानप्रस्थीनाम् एकान्तवासी जीवनं सविशदं वर्णितम् अस्ति। अतएव वयं पश्यामः यत् एकान्तवासस्य कृते शास्त्रीय यद् वर्तते नाम महत्त्वं स्वीकृति, शास्त्रीय स्वीकृति तत् सर्वत्र अस्ति। वेदान्ते अवश्यम् एकान्तवासस्य आवश्यकता अस्ति, यतः नाम ब्रह्मोपलब्धि अनया विना नाम अनेन विना न भविष्यति। अतएव तत्रापि बहुत्र वर्तते। केवलं विद्यारण्यस्वामिनः नाम उदाहरणं ददामि। तत्र पञ्चदश्यां सः वदति नाम गर्भ एव शयानः सन् वामदेवो अवबुद्धवान्। वामदेव ऋषि मातृगृहे एकान्तवासे आसीत्। तत्रैव नाम बोधिं प्राप्तवान्। पुनरपि सः विद्यारण्यस्वामी वदति यत् अस्माकं चैतन्यस्वरूपः सः अस्माकं शरीरे एकान्तवासे अस्ति। नेत्रे जागरणं, कंठे स्वप्नः, सुप्ति हृदयाम्बुजे आपादमस्तकं देहं व्याप्य जागर्ति चेतनः। तथैव योगशास्त्रे नाम बहवः मन्त्राः नाम बहूनि सूत्राणि सन्ति, यत्र एकान्तवासस्य नाम व्यञ्जना वर्तते, व्यङ्ग्यार्थः वर्तते। नाम मूलतः अष्टसूत्राणि सन्ति, सर्वाणि न वदामि। वितर्क विचार आनंद अस्मितानुगमात् संप्रज्ञातः जपः तपः स्वाध्याय ईश्वर प्रणिधानानि क्रियायोगः। एतेषु मन्त्रेषु एकान्तवासस्य आवश्यकता ध्वन्यते। एवं च अग्रतो गत्वा पश्यामः न्यायशास्त्रे अपि एकान्तवासस्य स्वीकृतिः उपदेशश्च प्राप्यते। तत्र न्यायशास्त्रे 4th अध्याये महर्षि गौतमः वदति यद् वने पर्वतगुहायां नदीकूले च एकाकी स्थित्वा ध्यानाभ्यासः करणीयः इति सः वदति। तथैव काव्यशास्त्रेपि काव्यकर्मणि एकान्तवासस्य आवश्यकता। उदाहरणतः राजशेखर वदति ध्यानं रत्नशिला गृहेषु। पुनरपि काव्यकर्मणि कवेः समाधिः परं व्याप्रियते। 10th पुनः वदति यद् कवयः चतुष्प्रकारकः भवन्ति। प्रथम प्रकारकः यः असुर्यं पश्यः, सः केवलम् एकान्तवासे एव कवितां करोति। असुर्यं पश्यः नाम कवयः चतुष्प्रकारकः। असुर्यं पश्यः निसन्न दत्तावसरः प्रायोजनिकः। किन्तु असुर्यं पश्यः यः, तस्य कृते कविता रचनार्थम् एकान्तवासः एव आवश्यकता अस्ति। कविकण्ठावरणे खेमेन्द्रोऽपि तथैव वदति मंत्रसाधनं जपं ध्यानं कविभिः अवश्यं कर्तव्यं। तदर्थं सः नाम कारिकाः लिखति भवति शुभमतीनां मंत्रसिद्धं कवित्वम् एतां नमः सरस्वत्यै यः क्रिया मातृकां जपेत् अक्षराभरणं ध्यायेत् वाङ्मय अमृतवर्षिणी। अनेन भावेन सः नाम वाङ्मय मंत्राणां क्रिया मातृकां नाम कख गघ इत्यादिकं सर्वं किमपि जपनम् एकान्ते कर्तुं सः उपदिशति। अनेन भावेन अस्माकं भारतीय संस्कृत शास्त्रेषु एकान्तवासस्य महत्त्वं बहुवर्णात्मकं बहु वैशिष्ट्यमयं च। धन्यवादः। नायक धन्यवाद अर्पयामि अरुण रंजन मिश्र महाभागाय। यदा संस्कृत भाषायां कथितं जपतो नास्ति पातकम्। अथ डॉक्टर पंकज कुमार मिश्रः। डॉक्टर पंकज कुमार मिश्र महाभागः संस्कृत जगति सर्वदा श्रुतो दृष्टस्य अयं महाभागः प्रायशः 25 वर्षाणाम् अध्यापनक्रमेण अनेन न केवलं समीक्षा जगत् संवर्धितं प्रत्युत प्रत्यग्रचिन्तनैः पारंपरिक भ्रान्तयोऽपि विदूरीकृताः सन्ति। दर्शन साहित्य इतिहास संस्कृत अभिलेखन शास्त्र प्रभृति विषयाणां विशेषज्ञेन अनेन छात्रोपयोगिनी विद्वद् विवेच्याश्च नवसंख्याकाः ग्रन्थाः विरचिताः सन्ति। दूरदर्शन आकाशवाणी अणियोर धारावाहिक परिचर्चा वार्तावाचक अभिनय भवतां बहुमुख प्रतिभायाः कतिपयाः बाह्यरेखाः। विद्यालय महाविद्यालय विश्वविद्यालयानां विभिन्न समिति संस्थाभ्यः सम्बद्धोऽयं प्रशासनिक दक्षतायाः पर्याय।
सम्प्रति महाभागः स्टीफेन्स् सेण्ट् स्टीफेन्स् विद्यालयस्य संस्कृतविभागे असोसिएट् प्रोफेसर् रूपेण कार्यं करोति। इदानीं पङ्कजकुमारमिश्र महाभागं प्रार्थयामि परिचर्चायाः विषयस्योपरि भाषणं कुर्वन्तु। पङ्कजकुमारमिश्र महाभागः। सर्वेभ्यः नमः। मत्कृते हर्षस्य विषयोऽयं यत् साहित्याकादम्या अत्र व्याख्यानाय चितः। महत् सौभाग्यमिदं मत्कृते। अस्तु, विषयस्योपरि अत्र वक्तव्यम्। अहम् आरभे। भारतीय संस्कृतौ एकान्तवास इत्याचरणं नैव खलु प्रत्यग्र शब्दसर्जनं, परं यथा अद्य एतादृशः समयः अवाप्तः, कालः समुपस्थितः, एतस्मिन् काले अस्याचरणम् आवश्यकम्। यद्यपि भवभूतिना कथितमस्ति यत् कालो ह्ययं निरवधि विपुला च पृथिवी, तथापि न ज्ञायते उत वा सूचना एव कस्माचिदपि स्रोतसः प्राप्यते यदेकान्तवासस्य एतादृक् जनपदोध्वंसकारिणी, मनः प्रमाथिनी, सभ्यता विनाशकारिणी, संबंध ह्रासकारिणी स्थितिः कदाचित् पुरा काले आसीन्न वा। विपत्तेरावत्तेर्वा जनपदोध्वंसस्य संक्रमणस्य वा संदर्भः प्रायशः समुपलभ्यते सर्वत्र। यथा कौटिल्य अर्थशास्त्रे दैवादग्निरुदकं व्याधिः प्रमारो विद्रवो दुर्भिक्षमासुरी सृष्टिः इत्यापदः अत्र प्रमारो नाम महामारी इति अस्य उल्लेखः प्राप्यते। चरकोऽपि आत्मविरचितायां संहितायां कथयति यत् प्रकृत्यादिभिर्भावैर्मनुष्याणां येन्ये भावाः सामान्याः तद्वैगुण्यात् समानकालाः समानलिङ्गाश्च व्याधयोभिः निर्वर्तमाना जनपदमुध्वंसयति इति सविशेषम् अत्र ध्यातव्यम्। परं तस्मिन्नर्थे यत् खलु अत्र दृश्यते एकान्तवासस्य उल्लेखः स्फुटत्वेन नैव अवाप्यते। अपवादो भवतु नाम एतत् प्रतीपं सर्वस्वीकृतस्य श्रेष्ठ जनानुचरितस्य ऋषिमुनि प्रवर्तितस्य एकान्तवासस्य वर्णनं न केवलं प्राचीन संस्कृत शास्त्रेषु प्राप्यते, प्रत्युत परंपरा परिपूरित प्राचीन जीवन शैल्यामपि प्रतिमानवं प्रायशः अनुभूयते। अतः खलु अत्रेदं सविशेषं प्रतिपाद्यं प्रवर्तितव्यं वा यत् प्राचीन संस्कृत शास्त्रेषु वर्णितम् एकान्तवासस्य किं वैशिष्ट्यम्। आदौ किं नाम एकान्तवासः, को नाम एकान्तवासः। जीवनं जीवनस्य च समस्यां समाधातुं जनसमूहं विहाय सर्वस्वं परित्यज्य जनशून्यस्थलं समाश्रयन्ति, आत्मचिन्तनं कुर्वन्ति, परमात्म प्रहेलिकां समादधति मानवाः यत्र यदा च तत्र तदा सा च व्यवस्था एकान्तवासः कथ्यते। साम्प्रतम् एकान्तवासः क्वारंटीन्, सेल्फ आइसोलेशन, सॉलिट्यूड इत्यस्य पर्यायः मन्ये। उभयोः एकान्तवासस्य क्वारंटीन् इत्यस्य च उद्देश्यं पृथक् भवितुमर्हति। भवत्यपि अद्यतनीयः एकान्तवासः मन्ये मानसिक दण्डाय, ऋणात्मक व्यवहाराय वर्तते, रोग संक्रमणं च निरोद्धुं वर्तते। परं पुराकालिकः एकान्तवासः ज्ञानार्जनाय, पूतव्यवहाराय, प्रायश्च कर्मणे च प्रायः अंगीक्रियते स्म। चिन्तन मनन निधिध्यासनार्थं भवति स्म। पुनः अस्य एकान्तवासस्य किं प्रयोजनम्? मान्याः अस्माकं शास्त्रेषु प्रवासस्यास्य शाश्वतिकं लक्ष्यम् एकान्तिकम् आत्मोन्नयनम् इति। सन्तति शिक्षार्थं गुरुकुलवासः, प्रखर ज्ञान साधनार्थम अरण्यवासः, ध्यान साधनार्थम हिमाद्रिवासः, ईश्वरानुभूत्यर्थम स्वरूप ज्ञानोपलब्ध्यर्थम च गुह्य गुहावासः, अज्ञात वासो वा। एतदर्थं स्वजनः, परिवारः, समाजो वा नैव व्यवधानम् अपितु संबलमेव आसीत्।
लक्ष्यं तु आत्म परिष्कार एव वस्तुतः अंतरात्म स्वरस्य सम्मानमेव। मान्याः एकांत वासोयं मन्ये द्विविधः वर्तते। अस्य प्रायशः द्विविधं रूपं दृश्यते, अल्पकालिकं दीर्घकालिकं च। प्रथमे तावत् तात्कालिक समस्यायाः समाधानं प्रधानोद्देश्यं, द्वितीयं च पारमार्थिकी जिज्ञासा। एकान्तवासः यथा आनन्दमयी भवति तथैव पीडादायी अपि। यतो हि एकः सर्जकः क्रान्तदृष्टि कविः स्वीये एकान्तवासे विचार, कल्पना, भावना, वेदना, संवेदनानां च सर्वोच्च शिखरे तिष्ठति। चिन्तनक्षणेषु स निर्बाधो निर्बन्धो निर्लिप्तो वा भवति। आस्था, श्रद्धा, विश्वास, भक्तिस्तवन प्रणिधानादि भावाः एकान्तवासे मन्ये वरमेव। अतः खल्वयम् आनन्ददायकः। किं बहुना योग शास्त्र प्रवर्तितस्य यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधि संबलितः अष्टांग योगस्तु एकान्तवासाय एव प्रेरयति, उत्प्रेरयति, संप्रेरयति च। परं यदा पीडा शमनार्थं पश्चात्ताप निवारणार्थं शापावधि यापनार्थं च एकान्तवासः क्रियते तदायं भवति पीडादायकः। तत्क्षणे नैराश्यं, विश्वासहीनता, अवसादः, कुंठा प्रभृति विरोधी भावना मनसि प्रादुर्भवति। जीवनं च विपर्यस्तं भवति। अतः खल्वयं पीडादायकोऽपि। शास्त्रे एकान्तवासस्य बहुविधानि रूपाणि प्राप्यन्ते। तत्खलु तानि खलु प्रवासः, गुहावासः, अरण्यवासः, समुद्रगृहवासः, हिमाद्रिवासः, वनवासः, कल्पवासः, जलवासः। अन्यच्च ध्यानं, भक्तिस्तवनं, ईश्वर प्रणिधानं, राजनीतिक मंत्रणार्थम। किरातार्जुनीयस्य प्रथम सर्गे वनेचरः रहसि युधिष्ठिरं मिलति। अतः खलु तत्र मंत्रणार्थम कोपभवनं, कैकेयी तत्र कोपभवनं समागच्छति। तो तर्हि मन्ये बहुविधानि तत्र रूपाणि सन्ति एकान्तवासस्य। एतत् सर्वाणि रूपाणि अस्माकं शास्त्रे सोदाहरणं प्राप्यते, विद्यते च। प्रवासोऽपि एकान्तवास एव। केचन प्रशंसन्ते यत् तीर्थानाम् अवलोकनं परिचयः सर्वत्र वित्तार्जनं, नानाश्चर्य निरीक्षणं चतुरता बुद्धेः प्रशस्ता गिरः, एते सन्ति गुणाः प्रवास विषये। केचन च विनिन्दन्ति अहो नु कष्टं सततं प्रवासः। पारंपरिकः कल्पवासोऽपि एकान्तवास एव। कल्पवासस्य अर्थो भवति संगमतटे, नदीतटे वा वासः। कुंभे कल्पवासस्य विशिष्टं महत्त्वं वर्तते। कल्पवासः वेदकालीनारण्य संस्कृते रवदानमिति। ऋषिभिः गृहस्थेभ्यः कल्पवासः परिकल्पितः। अस्मिन् कल्पवासावधौ गृहस्थाः पर्णकुट्यां निवसन्ति। पद्मपुराणे अस्योल्लेखः प्राप्यते। कानिचन उदाहरणानि अत्र द्रष्टव्यानि सन्ति। महाभारते दुर्योधनस्य जलवासः, शारीरिक तापस्य विमोचनार्थं दुर्योधनेन एकान्तवासत्वेन जलवासः स्वीकृतः, अंगीकृतः। किरातार्जुनीयस्य उदाहरणं मया अत्र पुरस्कृतमेव। पद्मावत्याः समुद्रगृह गमनं मिश्र महाभागेन पूर्वमेव तत्र स्थापितम्। कैकेय्याः कोपभवनवासः मयोपि उदाहृतः। यक्षत्वेन रामगिर्याश्रमेषु कालिदासस्य वर्षावधिमेकान्तवासः। केन जानन्ति मेघदूतस्य रचना विषये। तत्र वर्षावधिपर्यन्तं यक्षस्य वासः मन्ये सर्वविध सुलभः एकान्तवासः। अभिज्ञान शाकुन्तले शकुन्तलायाः स्मृत्या गमने दुष्यन्तोऽपि क्षणात् क्षणाय एकान्ताश्रयं गृह्णाति। कुमार संभवे पार्वत्याः तपोवन गमनं पंचम सर्गे पार्वती कथयत्यपि यत् कदाचिदासन्न सखी मुखेन सा मनोरथज्ञं पितरं तपस्विनी अयाचतारण्य निवासमात्मनः। अरण्य निवासम अयाचत सा फलोदयांताय तपः समाधये। अन्ते अहं कथयामि यत् सभ्यता परिवर्तिता,
जीवन शैली परिवर्तिता, विचारः परिवर्तितः, मूल्यं परिवर्तितं, यन्न परिवर्तितं यन्न परिवर्तिता सास्ति भारतीया संस्कृतिः। अस्यैव संस्कृतेर न्यासो वर्तते एकान्तवासः, अपि च दुःखं न्यासस्य रक्षणम्। एकान्तवासः अस्मत्कृते स्वाभाविकावदानं साम्प्रतम् आवश्यकता, आपत्कालिकी जाता इयम् आवश्यकता। पुनरपि अस्याचरणम् आत्मिको नयनार्थं करणीयमेव। अस्यामेव राष्ट्ररक्षणं, संस्कृतिरक्षणं, सभ्यतारक्षणं, विश्वरक्षणं च अस्माभिः ऋषिभिः प्रवर्तितः एकान्तवासोऽयं परिपालनीय एव। अस्मिन्नेव सन्निहितं निहितं सुनिहितं अस्माकं सत्यं शिवं सुन्दरम् इति। पुनः सर्वेभ्यः नमः। नैके धन्यवादान् अर्पयामि पंकज कुमार मिश्र महाभागाय। अथ भरतभूषण दत्त महाभागः। अयं महाभागः अध्ययन अध्यापनां विशेष रुचिः वर्तते। संस्कृतभाषायां 6 पुस्तकानि प्रकाशितानि सन्ति। तेषु वनवैभवम् इति संस्कृत काव्यसंग्रहः साहित्य अकादेम्याः युव पुरस्कारेण पुरस्कृतो वर्तते। समसामयिका समाजे संस्कृतम् इति अन्यदेकं पुस्तकं बहुलतया लोकदत्तं जातम्। एवमेव पुत्र्याः ऋणमानीय इति ओडिया कथा ग्रन्थं संस्कृतभाषायाम् अनुवादं कृतवान्। अयं महाभागः ओडिया भाषायां 3 पुस्तकानि प्रकाशितानि। पाण्डिचेरीस्थस्य श्री अरविंद सोसाइटी संस्थायाः बालसाहित्य परिषद पक्षतः तथा ओडिशा युव छात्र संगठन पक्षतः प्रस्तुतः अस्ति अयं महाभागः। सम्प्रति डॉक्टर भरतभूषण दत्तः तिरुपतिस्थस्य राष्ट्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागे सहाचार्यरूपेण कार्यं करोति। इदानीं भरतभूषण महाभागं प्रार्थयामि अस्याः परिचर्चायाः भाषणं करोतु। भरतभूषण महाभाग। धन्यवादाः। ओम श्री परमात्मने नमः। भारत सर्वकारस्य संस्कृति मंत्रालयस्य अधीने केन्द्रीय साहित्य अकादेमी वर्तते। केन्द्र साहित्य अकादेम्यः अयं कश्चन अभिनव प्रयासः वर्तते यत् अस्मिन् कोरोना इति विश्व महामारी समये सर्वेपि भाषाविदः ये वर्तन्ते, संस्कृतज्ञाः ये वर्तन्ते समग्रे विश्वे, ते सर्वेपि संस्कृतज्ञाः संस्कृत भाषायाः महत्त्वं किञ्चित् जानन्तु। एवमेव संस्कृते अपि एकान्तवासस्य विधि, एकान्तवासस्य विधानं वर्तते इति सर्वे एतस्मिन् विषये किञ्चित् जानन्तु इति केन्द्र साहित्य अकादेम्याः अयं प्रयासः अवश्यम् अभिनन्दनीयो वर्तते। धन्यवादः। विशेषतया धन्यवादः। अस्माकम् अयं विषयः वर्तते प्राचीन शास्त्रेषु एकान्तवासस्य वैशिष्ट्यम्। एकान्तवासः यद्यपि अस्मिन् समये कोरोना इति समये विशेषतया बहुलतया अस्य प्रचारः अस्ति, परन्तु अस्माकं भारतवर्षे एकान्तवासस्य स्थानं बहु प्राचीनं वर्तते। भारतस्य संस्कृतिः भवति विश्वस्य प्राचीना संस्कृतिः। भारतस्य साहित्यं वर्तते विश्वस्य प्राचीनं साहित्यं, वेदसाहित्यं, वेदतत्त्वं वर्तते विश्वस्य प्राचीनं तत्त्वम्। अतः वैदिकतत्त्वम् एवमेव आधुनिकं तत्त्वम्, आधुनिकं साहित्यं सर्वप्राचीनम् एवमेव आधुनिकमपि इदानीं यत् साहित्यम् अस्माभिः विरच्यते तत्र सर्वत्रापि एकान्तवासस्य महत्त्वपूर्णं योगदानं वर्तते। कथमिति यदि वयं विचारयामः तर्हि वयं वेदमन्त्रेषु विशेषतया ऋषयः कथं साधनां कुर्वन्ति, ऋषीणां साधना, ऋषीणां तपः, विश्वस्य मङ्गलनिमित्तं ऋषीणां यत् योगदानं तत्सर्वमपि योगदानम् एकान्तवासनिमित्तमेव तत्र जातमिति अस्माभिः वक्तुं शक्यते। यदि ते सर्वेपि अरण्येषु भिन्न भिन्न हिमालय प्रकृतिषु स्थानेषु यदि एकान्तवासं कृत्वा विश्वहिताय स्वकीयं जीवनं समर्पणं न कुर्वन्ति स्म
तर्हि इदानीं भारतस्य स्थानं समग्रे विश्वे प्रथममिति अस्माभिः परिगणयितुं न शक्यते इति अस्माभिः वक्तुं शक्यते। भवतु श्रीमद्भगवद्गीतायां भगवान् श्रीकृष्णः उद्धवं प्रति वदति विविक्त एव उपासते। अत्र विविक्त इत्यस्य शब्दस्य अयमर्थः एकान्तः, अर्थात् उपासना सर्वदा एकान्त भावेन भवेत्। तत्र विशेषतया अस्माकं भारतीय संस्कृतिः या वर्तते तत्र चत्वारः आश्रमाः सन्ति। आश्रमधर्माः इत्यपि केचन वदन्ति। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमः। तत्र एतेषु आश्रमचतुष्टयेषु विशेषतया ब्रह्मचर्याश्रमे एवमेव सन्न्यासाश्रमे एकान्तवासस्य महत्वपूर्णं स्थानं वर्तते। ब्रह्मचर्याश्रमे यदि ब्रह्मचारी एकान्तवासं न करोति तर्हि तस्य ब्रह्म साधनं, तस्य अध्ययनं, तस्य अध्यापनम् एतत् सर्वं कदापि सफलं न भविष्यति इति विचारः। एवमेव यदि कश्चन सन्न्यासी सः यदि एकान्तवासे न भवति तर्हि तस्य साधनायाः फलं न मिलति। अस्य प्रमाणम् इदानीमपि हिमालयस्य गुहायां, हिमालये भिन्न भिन्न आश्रमेषु तत्र सन्यासिनः एकान्तवासं कुर्वन्ति इति प्राचीनकाले या परम्परा आसीत् वाल्मीकि व्यासप्रभृतीनां समये, इदानीमपि सा परम्परा अस्माकं स्वामी शिवानन्दः भवतु, दयानन्दः भवतु, एवमेव अन्ये सर्वेपि स्वामिनः एकान्तवासं कृत्वा स्वकीयं साधनं स्वसाधनां कृतवन्तः। तदर्थं कश्चन कविः लिखति, प्रातः समुत्थाय तपस्विवर्यः नभो विभान्तं तपनं प्रणौति, संसार दुःखं परिहातुमेषः अरण्यवासे मनुते सुखं वै। अरण्यवासः करोति कवि तत्र सन्यासी, किमर्थं न संसारस्य दुःखं दूरीकर्तुं सः भगवतः शिवस्य ध्यानं करोति। शान्तरसस्य उदाहरणे एकम् अत्यन्तं सुन्दरम् उदाहरणं वर्तते। अहो वाहारे वा कुसुमशयने वा दृशति वा अन्ते सः कथयति क्वचित् पुण्यारण्ये शिव शिव शिवेति प्रलपतः। अतः सः सन्यासी, सः पुण्यारण्ये न कोऽपि जनः यत्र वर्तते, सम्पूर्णम् अरण्यं, सम्पूर्णम् एकान्तस्थानं, जनशून्यं स्थानं, तत्र शिवः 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 इति प्रलापं करोति कश्चन सन्यासी। अयं भवति एकान्तवासस्य, इदं भवति वैशिष्ट्यं यत् सर्वेपि सन्यासिनः एकान्तवासं कृत्वा अस्माकं देशस्य मङ्गलमेव कृतवन्तः। अनन्तरं वयं गच्छामः सर्वसङ्गपरित्यागैः सङ्गतं चरणः इति कथयति। निमेषद्वयमेव अस्ति, अवशिष्यते। अस्ति, सत्यं। तर्हि सर्वसङ्गपरित्यागैः सङ्गतं चरणं वयः इति अस्माकं सन्यासिनां, तत्र सन्यासिनां कृते एकान्तवासस्य महत्त्वं वर्तते इति अस्माकम् आश्रमधर्मेषु वर्तते। एवमेव आयुर्वेदशास्त्रं प्रति यदि वयं गच्छामः, इदानीं कोरोना वर्तते, एतदर्थम् आयुर्वेदशास्त्रे लिखितमस्ति यत् यदि कदाचित् संक्रमणः भवति तदानीम् एकान्तवासमाध्यमेन एव एतस्य संक्रमणस्य या प्रक्रिया वर्तते तां प्रक्रियां वयं कदाचित् तत्र दूरीकर्तुं वयं शक्नुमः। भगवान् श्री जगन्नाथः कथयति सेवा वर्तते जगन्नाथस्य। एवमेव भगवान् श्री वेङ्कटेशः स्वकीयं स्थानं त्यक्त्वा तिरुमालायाम् एकान्तवासं करोति, तत्रापि एकान्त सेवा वर्तते। एवमेव अस्माकम् उमासम्भवे पार्वती सा एकान्तवासं कृत्वा भगवतः शिवस्य ध्यानं कृतवती। तथैव अर्जुनस्य एकान्तवासविषये अस्माकम् आलोचना अपि बहुधा जाता वर्तते अस्मिन् सन्दर्भे। तथैव एकान्तवासः समग्रे भारते अत्यन्तं प्रसिद्ध परंपरा, ऐसा परंपरा वर्तते। एकान्तवास माध्यमेन रोगस्य निराकरणं, तथैव अस्माकं भगवत प्राप्तिः, मोक्ष साधनं, तथैव विद्याध्ययनम्, एवमेव विशेषतया जीवने शान्ति प्राप्त्यर्थम् एकान्तवासस्य अत्यन्तं महत्त्वपूर्णं वैशिष्ट्यं वर्तते इति अस्माकं भारतीय संस्कृतिः, भारतीया परंपरा, भारतस्य विविध पंडितानां मतं वर्तते इति उक्त्वा विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतम्। नैक धन्यवादान् अर्पयामि भरतभूषण रथ महाभागाय। साहित्य अकादेम्याः मान्य सचिव महोदयस्य डॉक्टर के श्रीनिवासराव जी पक्षतः भवद्भ्यः सर्वेभ्यः ताञ्जलिबद्ध धन्यवादान् पुनरेकवारम् अर्पयामि। तुर्ये एवं वक्तुं शक्यते यत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु।
Thank you.